अभिवादये, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। पेरिस् ओलम्पिक् इत्येतस्यां प्रतियोगितायां नीरज चोपड़ा इत्येषः भारताय अर्जितवान् प्रथमं रजतपदकम्। राष्ट्रपतिना प्रधानमन्त्रिणा च तस्मै प्रदत्ताः शुभकामनाः। तत्रैव मल्लक्रीडायाम् अद्य अमन सहरावतः कांस्यपदकं प्राप्नुयात् इत्यस्ति आशा। न्यूजीलैंड देशस्य यात्रायां गता राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य ऑकलैंड स्थले समाचर्यमाणे नागरिकाभिनन्दनसमारोहे स्यात् समुपस्थिता। तावत् देशत्रयस्य यात्रायाः अन्तिमचरणे राष्ट्रपतिः अद्य तिमोर लेस्ते इति देशं प्राप्नुयात्। लोकसभायाम् ऐषमः रेल संशोधन विधेयकं समेत्य 4 विधेयकानि उपस्थापितानि भवेयुः। विधेयकद्वयं च अवलम्ब्य भवेत् अद्य चर्चा। तत्रैव राज्यसभायां वैयक्तिक विधेयकेषु अस्ति प्रस्ताविता चर्चा। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य मालदीवदेशस्य 3 दिनात्मिक्यै यात्रायै गच्छेत्। यात्रायाः उद्देश्यमस्ति देशद्वयमन्तरा सुदृढ सहयोग समेधनम् इति। अथ अद्य प्रभृति सम्पूर्णे अपि देशे समारभते हर घर तिरंगा इति प्रतिगृहं त्रिवर्णध्वजः इत्येतदभियानम्। प्रधानमन्त्री नरेन्द्र मोदी स्वाकृष्ट छायाचित्र प्रकाशनार्थं जनान् समाहूतवान्। साम्प्रतं वार्ताः विस्तृतीकृताः। टोक्यो ओलम्पिक इत्येतस्यां प्रथितप्रतियोगितायां स्वर्णपदकविजेतृचरः भारतीयकुन्तकक्रीडकः नीरज चोपड़ा इत्यसौ ह्यः पेरिस् ओलम्पिक इत्यत्र पुनरपि पदकं विजितवान्। नीरज चोपड़ा इत्येतेन प्रायः 1.89 मीटर् मितं प्रक्षेपं विधाय रजतपदकमाप्तुं साफल्यमवाप्तम्। तदीयं साफल्यमेतत् अभिलक्ष्य राष्ट्रपति प्रधानमन्त्रिभ्याम् अपि वर्धापनसन्देशाः ख्यापिताः। नीरज चोपड़ा इत्यसौ च अभिनन्दितः। यद्यपि तदीयारम्भः त्रुटिपूर्णप्रदर्शनेन जातः, परं द्वितीयप्रयासतः तस्य भद्रतरं प्रदर्शनं समक्षमागतम्। सत्यपि एवम् असौ स्वर्णपदकेन तु वञ्चितः जातः। अवधेयास्पदम् अस्ति यत् नीरजेन अनारतं द्वितीयायाम् ओलम्पिक् प्रतियोगितायां पदकमाप्तमस्ति। असौ ओलम्पिक् प्रतियोगिताद्वये स्वर्णरजतरूपस्य पदकद्वयस्य विजेतृत्वेन भारतीयसन्दर्भे प्रथमः क्रीडकः संवृत्तः। पेरिस् ओलम्पिक् इत्यत्र हॉकी क्रीडायां भारतीयेन पुरुषदलेन भद्रतरप्रदर्शनपुरस्सरं कांस्यपदकं जितमस्ति। ह्यः क्रीडितायां स्पर्धायां भारतेन स्पेन् दलम् 1 गोलाङ्कापेक्षया गोलाङ्कद्वयेन पराजितम्। एवं भारतीयदलेन अनारतं द्वितीयायाम् ओलम्पिक् प्रतियोगितायां कांस्यपदकं विजितम् इति अवधेयास्पदतां भजते। न्यूजीलैंड देशस्य यात्रायां गता राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य ऑकलैंड स्थले आयोजयिष्यमाणे नागरिकाभिनन्दनसमारोहे सम्मिलिता भवेत्। ततः अनन्तरं राष्ट्रपतिः निजदेशत्रयस्य यात्रायाः तृतीये अन्तिमे च चरणे तिमोर लेस्ते इति देशं प्रति गच्छेत्। इतः पूर्वं राष्ट्रपतिपदासीना द्रौपदी मुर्मुः न्यूजीलैंड देशस्य 3 दिनात्मके यात्रावधौ तत्रत्यं विदेशमन्त्रिणम् अथ उपप्रधानमन्त्रिणं विन्स्टन् पीटर्स् इत्येतं च मिलितवती। लोकसभायाम् अद्य विधेयकचतुष्टयम् उपस्थापितं स्यात्। एतेषु ऐषमः बैंक विधि संशोधन विधेयकं, समुद्रद्वारा वस्तुवहनपरं विधेयकं, वहनपत्र विधेयकम् अथ रेल संशोधन विधेयकम् इत्येतानि विधेयकानि सम्मिलितानि सन्ति। एतेन सममेव सदने विचारणार्थम् अभ्युपगमनार्थं च महत्त्वपूर्णं विधेयकद्वयमपि उपस्थापितं स्यात्। एतदतिरिच्य राज्यसभायाम् अद्य विभिन्नैः विधायि कार्यैः सममेव प्रश्नकालावधौ विभिन्नमन्त्रालयेभ्यः प्रश्नाः अपि प्रक्ष्यन्ते। सहैव उच्चसदने अपि वैयक्तिकविधेयकानि अवलम्ब्य सांसदाः चर्चां समाचरेयुः। ह्यः केन्द्रीय संसदीय कार्यमन्त्री किरेन रिजिजू इत्यसौ लोकसभायां वक्फ बोर्ड इत्येतेन सम्बद्धं संशोधनपरं विधेयकं
प्रस्तुतवान्। तेलुगुदेशं पार्टी, शिवसेना, जदयू इत्येतेषां दलानां संशोधनपरं विधेयकम् एतत् प्रबलतया समर्थितम्। केन्द्रीयमन्त्री तावत् विपक्षं संशोधनविधेयकस्य समर्थनार्थम् आहूतवान्। असौ अवदत् यत् सम्पूर्णं वक्फमण्डलं गृहीतमिव अस्ति, अथ च साधारणमुस्लिमजनाः ये न्यायं न प्राप्नुवन् तेभ्यः समीचीनस्थित्यर्थं विधेयकस्य एतस्य आनयनं जातमस्ति। वस्तुतः पदक्षेपः एषः इतिहासे समंकितः स्यात्। बॉडी का जो फ्रीडम है उसमें कोई हस्तक्षेप नहीं किया जा रहा है, ना ही संविधान का किसी भी अनुच्छेद का इसमें उल्लंघन किया गया है। और अब सुप्रीम कोर्ट का एक केस का मैं हवाला देना चाहूंगा, ब्रह्मचारी वर्सेस स्टेट ऑफ वेस्ट बंगाल। इसमें सुप्रीम कोर्ट ने क्लियरली रिलीजियस डिनोमिनेशन का बारे में रूलिंग दिया गया है। इसमें हमने जो ब्रॉड बेस किया है, किसी का हक छीनना तो बात छोड़ दीजिए, जिनको हक नहीं मिला है उनको हक देने के लिए ये बिल लाया गया है। वक्फ बोर्ड इत्येतेन सम्बद्धस्य ऐषमः संशोधनविधेयकस्य लोकसभायां ह्यः प्रस्तुतिम् अभिलक्ष्य केन्द्रीयमन्त्री प्रह्लाद जोशी उक्तवान् यत् न कश्चन अपि लक्ष्यीक्रियते। वस्तुतः मुस्लिम महिलानां शक्तीकरणाय वास्तविकरूपेण ये भूमिस्वामिनः तेषां स्थितिं समीकर्तुं च एतेन निर्णयः विधास्यते इति। जामा मस्जिद इत्येतेन सम्बद्धायाः समितेः अध्यक्षः मुश्ताक इत्यसौ तावत् वक्फ बोर्ड इत्येतेन सम्बद्धस्य संशोधनपरस्य विधेयकस्य समर्थनं विहितमस्ति। तदनुसारेण एतेन वक्फ बोर्ड इत्यस्य स्वामित्वेन अन्वितासु सम्पत्तिषु पारदर्शिता आगच्छेत् इति। यद्यपि तस्य आग्रहः एषः यत् वक्फ बोर्ड इत्यस्य सम्पत्तिगतः स्वामित्वाधिकारः मुस्लिमजनेभ्यः एव दीयेत इति प्रशासनम् अध्यर्थितवान्। राज्यसभाध्यक्षः उपराष्ट्रपति च जगदीप धनखडः ह्यः विपक्षगतम् अभद्रम् उपद्रवपरं सन्ततं व्यवहारं हि आलक्ष्य अप्रसन्नतां प्रकटयन् सदनात् बहिः निर्गतवान्। संसदः उच्चसदने विपक्षः निरन्तरं विरोध्युद्घोषैः कोलाहलं जनयति स्म। तस्मिन्नेव काले राज्यसभाध्यक्षः अवदत् यत् विपक्षेण न मम प्रत्युत अध्यक्षपदस्य एव अपमानः क्रियते इति। केन्द्रीय मंत्री मनसुख मांडवीयाः राज्यसभायां स्वीय संबोधने न्यरूपयत् यत् मोदी प्रशासनस्य नेतृत्वे देशस्य आजीविका विरहिता प्रातिशत्यं न्यूनतरं जातम् इति। विपक्षं लक्ष्यीकृत्य तेन ख्यापितं यत् देशस्य निरन्तरं विकासः जायमानः अस्ति इति। एतादृश्यां परिस्थित्याम् अस्माभिः सर्वैः न कथमपि कुत्सिता राजनीतिः आश्रयणीया। अस्माभिः तु नूतनभारतस्य निर्माणार्थं सुस्पष्टतया स्वीयः योगः दातव्यः इति। अनएम्प्लॉयमेंट डाउन हुआ है, 3.2% हुआ है, जाके देख ले और मैकेनिज्म भी देख ले। इसलिए कंफ्यूजन में रहने की कोई आवश्यकता नहीं है, भ्रमित होने की कोई आवश्यकता नहीं है, अनाप चनाप हर चीज में पॉलिटिक्स करने की कोई आवश्यकता नहीं है। देश आगे बढ़ रहा है, नरेंद्र मोदी के नेतृत्व में देश बदल रहा है, आगे बढ़ रहा है, नया भारत का निर्माण हो रहा है। चलिए नए भारत के निर्माण में आपको साथ में आना है, आइए हम सब साथ में मिलकर 140 करोड़ की जनसंख्या नया भारत का निर्माण करें और विकसित भारत बनाएं। वरिष्ठः वामदलीयः नेता पश्चिमबंगाल राज्यस्य पूर्वमुख्यमन्त्री च बुद्धदेव भट्टाचार्यः ह्यः स्वीये दक्षिणवर्ति कोलकातास्थे आवासे निधनमुपगतः। असौ 80-वर्षदेशीयः आसीत्। बुद्धदेव भट्टाचार्यः वस्तुतः विगतकालात् श्वसनस्य समस्यया पीडितः अस्वस्थः च आसीत्। जम्मू कश्मीरस्य पूर्वमुख्यमन्त्री अथ नेशनल कॉन्फ्रेंस पार्टी इत्येतस्य दलस्य च नेता उमर अब्दुल्ला इत्यसौ उपत्यकायां विधानसभा निर्वाचनस्य आयोजनम् आलक्ष्य स्वप्रतिस्पन्दं प्रकटितवान्। तेन निर्वाचनायोगः शीघ्रमेव निर्वाचनाधिसूचनार्थं प्रार्थितः। यदाधारेण तत्र निर्वाचनपरा सज्जता आरब्धुं शक्येत इति। RBI इत्येतेन अपेक्षानुसारं प्रतिनिक्षेपमित्यां न किमपि परिवर्तनं विहितमस्ति। RBI इत्येतस्य अनारतं नवमी संगोष्ठी एषा आसीत् यत्र प्रतिनिक्षेपमितिः यथावदेव स्थापिता जाता।
बांग्लादेशे सनातनधार्मिकान् अल्पसंख्याकान् हि आलक्ष्य जायमानां हिंसामुद्दिश्य भारतीयविदेशमन्त्रालयेन वार्ताहरसम्मेलने चिन्ता प्रकटिता। अत्र प्रवक्ता रणधीर जायसवालः अवदत् यत् भारतं समग्रां परिस्थितिं सूक्ष्मेक्षिकया पश्यति, बांग्लादेशेन सह नित्यं सम्पर्कं च साधयदपि अस्ति इति। तत्र शीघ्रमेव विधिव्यवस्था पुनः स्थापयितुं शक्येत इति आशां भारतीयाम् अपि असौ वार्ताहरसम्मेलने प्रकटितवान्। विदेशमन्त्री डॉक्टर एस जयशंकरः त्रिदिनात्मिकीम् आधिकारिकीं यात्रामुद्दिश्य अद्य मालदीवदेशं गच्छेत्। एतस्याः यात्रायाः उद्देश्यं देशद्वयमन्तरा सुदृढसहयोगसमेधनमस्ति। इतः पूर्वं विदेशमन्त्री गतवर्षस्य जनवरी मासे मालदीवदेशं गतः आसीत्। अद्य प्रभृति आगस्ट मासस्य 15 दिनाङ्कं यावत् सम्पूर्णे अपि देशे हर घर तिरंगा इत्यस्य अर्थात् प्रतिगृहं त्रिवर्णध्वजः इत्यस्य अभियानस्य समारम्भः जायते। अत्रान्तरे प्रधानमन्त्री नरेन्द्र मोदी जनान् समाहूतवान् यत् ते स्वतन्त्रता दिवसावसरे हर घर तिरंगा .com इत्येतस्मिन् वेबफलके स्वाकृष्टं छायाचित्रम् उपस्थापयन्तु इति। तत्रैव केन्द्रीय संस्कृति पर्यटन मन्त्री गजेन्द्र सिंह शेखावतः कथितवान् यत् त्रिवर्णध्वजः भारतस्य ऐक्यं प्रदर्शयति, अथ स्वतन्त्रता दिवसावसरे सकलमपि विश्वं भारतस्य सामूहिकीं शक्तिम् अवलोकयेत्। देशभक्ति की भावना को बढ़ावा देने के लिए समुचित एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।